सुमुहूर्तमस्तु यातसुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणां ये ये ग्रहात्यन्तानुकूल्यतबलसिद्धिरस्तो मामहेश्वराभ्यां नमः लक्ष्मीनारायणाभ्यां नमः वाणीरण्यरूपाभ्यां नमः शशीचन्द्राभ्यां नमः संज्ञाभास्कराभ्यां नमः देवीं वाचं जनियन्त देवास्तां विश्वरूपाः हर्षगो वदन्ति तानमन्त्रेषु मूर्जन्दुहान देनोर्वागस्नानवशिष्टुदैतोऽयमुहूर्तसुमुहूर्तमस्तु यातसुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणां ये ये ग्रहात्यन्तानुकूल्यतबलसिद्धिरस्तो उमामहेश्वराभ्यां नमः लक्ष्मीनारायणाभ्यां नमः वाणीरण्यरूपाभ्यां नमः शशीवृन्दराभ्यां नमः संज्ञा भास्कराभ्यां नमः तेजमानस्य माताः पितृभ्यो नमः अग्नये नमः सर्वेभ्यो गुरुभ्यो महाजनेभ्यो इष्टदेवताभ्यो कुलदेवताभ्यो ग्रामदेवताभ्यो मण्डलदेवताभ्यो नमो नमः श्रीमहाकनकदुर्गदेवताभ्यो नमो नमः आजम्या नेत्राजम्या विष्णुर्नमः स्वाहा सनातनाय नमः स्वाहा जगन्मयाय नमः स्वाहा सानवे नमः सहपूर्णाय नमः रत्नसाय नमः सुपर्णसाय नमः विश्वाम्बराय नमः